श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं एकोनविंशः सर्गः। रामाग्रहीतभयो मन्त्रिभिः सह भूमिमवतीर्णौ विभीषणो रामचरणयोर्निपत्य अग्रजेन तिरस्कृतत्वमाहम् अहं शरणमागत इति प्रार्थयमानः पुनः रामेण सादरं पृष्टः स सर्वं रावणवृत्तं कथयति। राघवेणाभये दत्ते सन्नतो रावणानुजः विभीषणो महाप्राज्ञो भूमिं समवलोकयन् कात्पपातावनिं दृष्टो भक्तैरनुचरैः सह स तु रामस्य धर्मात्मा निपपात विभीषणः पादयो निपपातात् चतुर्भिः सह राक्षसैः अब्रवीच्च तदा वाक्यं रामं प्रति विभीषणः धर्मयुक्तं च युक्तं च साम्प्रतं सम्प्रहर्षिणम् अनुजो रावणस्याहं तेन चास्म्यवमानीतः भवन्तं सर्वभूतानां शरण्यं शरणं गतः परित्यक्ता मया लङ्का मित्राणि च धनानि च भवद्गतं हि मे राज्यं जीवितं च सुखानि च तस्य तद्वचनं श्रुत्वा रामो वचनम् अब्रवीत् वचसा सान्त्वयित्वैनम् लोचनाभ्यां पिपन्निव आख्याहि मम तत्त्वेन राक्षसानां बलाबलम् एवमुक्तं तदा रक्षो रामेणाक्लिष्टकर्मणा रावणस्य बलं सर्वम् आख्यातुमुपचक्रमे अवद्य सर्वभूतानां गन्धर्वोरगपक्षिणां ओरगपक्षिणां राजपुत्र दशग्रीवो वरदानात् स्वयंभुवः रावणानन्तरो भ्राता मम ज्येष्ठश्च वीर्यवान् कुम्भकर्णो महातेजा शक्रप्रतिबलो युधि रामसेनापतिस्तस्य महत् प्रहस्तो यदि ते श्रुतः कैलासे येन समरे मणिभद्रः पराजितः बद्धगोदाङ्गुलीत्रश्च अवद्वक्कवचो युधि धनुराधाय यस्तिष्ठन् न दृश्यो भवतीन्द्रजित् संग्रामे सुमहद्रुष्टुं नर्तयित्वा हुताशनम् अन्तर्धानगत श्रीमान् इन्द्रजिद् धन्ति राघव महोदग् महापार्श्वो राक्षसश्वाप्यकम्पनः अनीकपास्तु तस्यैते लोकपालसमायुधि दशकोटिसहस्राणि राक्षसां कामरूपिणां मांसशोणितभक्ष्याणां लङ्कापुरनिवासिनां सतैस्तु सहितो राजा लोकपालान योधयत् सह वै देवैस्तु ते भग्ना रावणेन दुरात्मना विभीषणस्य तु वृक्षस्तच्छ्रुत्वा रघुसत्तमः अन्वीक्ष्य मनसा सर्वामिदं वचनमब्रवीत् यानि कर्मापदानानि रावणस्य विभीषण आख्यातानि च सत्तत्वेन ह्यावगच्छामि तान्यहम् अहं हत्वा दशग्रीवं सप्रहस्तं सहात्मजम् अहं हत्वा दशग्रीवं सप्रहस्तं सहात्मजं राजानं त्वां करिष्यामि सत्यमेतत् शृणोतु मे रसातलं वा प्रविशत् पातालं वापि रावणः पितामह सकाशं वा न मे जीवन् विमोक्ष्यते अहत्वा रावणं सङ्ख्ये
सपुत्र जन बांधवम अयोध्याम न प्रवेक्ष्यामि त्रिभिस्तै भ्रातृभिस्सपे श्रुत्वा तु वचनं तस्य रामस्याक्लिष्टकर्मणः शिरस्यावन्द्य दुर्मान्मा वक्तुमेव प्रचक्रमे राक्षसानां वदे साह्यं लङ्कायाश्च प्रदर्शने करिष्यामि कथा प्राणं प्रवेक्ष्यामि च वाहिनीम् इति ब्रुवाणं रामस्तु परिष्वज्य विभीषणम् अब्रवी लक्ष्मणं प्रीतः समुद्राजलमानय तेन क्षेमं महाप्राज्ञम् अभिषिच्य विभीषणं राजानं रक्षसां क्षिप्रं प्रसन्ने मयि मानद एवमुक्तस्तु सौमित्रम् अभ्यषिच्छत् विभीषणम् मध्ये वानरमुख्यानां राजानं राजशासनात् तं प्रसादतु रामस्य दृष्ट्वा सद्य प्लवङ्गमाः प्रचुक्रुषुर् महात्मानं साधु साध्विति चाब्रुवन् अब्रवीच हनुमांश सुग्रीवश्च विभीषणं कथं सागरमक्षोभ्यं तरामवरुणालयं सैन्यैः परिवृता सर्वे वानराणामहौजसाम् उपायैरभिगच्छाम यथा नदनदीपतिं तराम तरसा सर्वे ससैन्यावरुणालयम् एवमुक्तस्तु धर्मात्मा प्रत्युवाच विभीषणः समुद्रं राघवो राजा शरणं गन्तुमर्हति स्वानितसगरेणायम् अप्रमेयो महोदतिः कर्तुमर्हति रामस्य ज्ञातेः कार्यं महोदतिः एवं विभीषणेनोक्तं राक्षसेन विपश्चिता आजगामार्त सुग्रीवो यत्र रामः स लक्ष्मणः ततश्चाख्यातुमारेभे विभीषण नवच शुभं सुग्रीवो विपुलग्रीवः सागरस्योपवेशनं प्रकृत्या धर्मशीलस्य रामस्याप्यरोचत स लक्ष्मणं महातेजा सुग्रीवं च हरीश्वरम् सत्क्रियार्थं क्रियादक्षं स्मितपूर्वम् अभाषत विभीषणस्य मन्त्रोऽयं मम लक्ष्मण रोचते सुग्रीवः पण्डितो नित्यं भवान् मन्त्रविचक्षणः उभाभ्यां सम्प्रदायार्थं रोचते यत्तदुच्यताम् एवमुक्तौ ततो वीरा उभौ सुग्रीवलक्ष्मणौ समुदाचार संयुक्तम् इदं वचन मूचतुः किमर्थं नौ नरव्याघ्र नरोचिष्यति राघव विभीषणेन संयुक्तम् अस्मिन् काले सुखावहम् अबद्धा सागरे सेतुं घोरेऽस्मिन् वरुणालये लङ्का नासाधितुं शक्या सेन्द्रैरपि सुरासुरैः विभीषणस्य शूरस्य यथार्थं क्रियतां वचः अलं कालात्ययं कृत्वा सागराय नियुज्यतां यथा सैन्येन गच्छाम पुरीं रावणपालिताम् एवमुक्तः कुशस्तीर्णे तीरे नदन नदीपतेः संविवेश तदा रामो वेद्यामिव दुहुताशनः इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे एकोनविंशः सर्गः।